ॐ श्री परमात्मने नमः नवमो जाया श्री भगवान उवाच इदं तु चेग्वहितमं प्रवेक्षामि न सूयवे ज्ञानविज्ञानसहितं यज्ञाता मोक्षेश्वर राजिविद्याराजिगह्यं पवित्रम् इदमुत्तमं प्रत्यक्षावगमं दारुणं सुसखं करुतमैव्ययम् अश्रद्धाना पुरुषा धर्मस्यास्य परं तपो अप्राप्यो मां निवर्तन्ते मृत्यु संसार वर्तमनि मया ततम् इदं सर्वं जगत् अव्यक्तिमूर्तिना मत्सानि सर्वभूतानि न चाहं तेषु वसुचिता न च मत्स्थानि भूतानि पश्चिमे योगमैश्वरं भूतप्रज्ञ च भूतस्तु ममात्मा भूतभावना यथाकाशस्थितो नेत्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानि त्वपुदाहरय सर्वभूतानि कान्तेय प्रकृतिं याति मामिकां कल्पिते पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं सामवष्टभ्य विसृजामि पुनः पुनः भूतग्रामम् इमं कृत्स्नम् अवशं प्रकृतिर्वशात् न चोर्मां तानि कर्माणि निर्जनन्ति धनञ्जय उदासीनवतासीनम् असक्तं तेषु कर्मसु मया देखेन प्रकृति सुयते सचराचरम् यतो नान्येन कान्तेय जगत् विपरिवर्तते अवजानन्ति मामूढा मानुषीं तनुमाश्रितं परं भावम् अजानन्तु मम भूतमहेश्वर मुगाशा मुगकर्मान् मुगज्ञाना विचेतसा रागसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिता महात्मानस्तु मां पार्थ दैवी प्रकृतिमाश्रिता भजन्ते अनन्यमनसो यथा भूतः जुमैव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रता नमस्तश्च मां भक्ता नित्ययुक्ता उपासते ज्ञानयज्ञेन चापेन्य यजन्तो मामुपासते एकतेन पृथक्तेन बहुधा विशतो मुखम् अहं क्रतुरहं यज्ञ सदाहम् अहम् औषधं मन्त्रोऽहमहमेवायम् अहम् अग्निः अहम् हुतम् पिताहम् ऐषि जगतो दाता पितामह वेदं पवित्रमोङ्कार ऋक्सामोयजुरेवच गतिर्वार्ता प्रभु साक्षी निवासा शरणं सुरत् प्रभव प्रलयस्थानं निदानं बीजमयव्ययम् तपामेहं महं वर्षं निगृह्णामि दुसृणामि च अमृतं चैव मृत्योश्च सत सत् चाहमर्जुन दैविद्या मां सोम पापूत पापा यज्ञैरिषिता स्वर्गतिं प्रार्थयन्ति ते पुण्यमासाज सुरेन्द्रलोकम् अश्नन्ति दैवान्दरिदेवभोगान् ते तं भुक्ता स्वर्गलोकं विशालम् क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनो प्रपन्न गतागतं कामकामा लभन्ते अनया चिन्तयन्तो मां ये जना पर्यपासते तेषां नित्याभियुक्ताना
yogakshemam vahamyaham. Yipyanya devata bhakta yajante shradhyanata. Kepi maam eva kaunti yoyajanta vidyapurvaka. Amhi sarva yajnanam bhuktacha prabhari vachanatu maam abhijananti. Tati nata chahanti che. Yanti deva vrata deva. Yatran yahati pratara vrata. Bhutani yahati bhuteja. Yadi mat yajanu bhimam. Patnam pushpam phalam toyam yome bhakta prayechati tatham bhakto prahratam ashinami prayitatmana yatkoroshi yat ashinashi yajohosi dadashi yat yatapaisaisya kaunteya tatkoroshu matarapan shubhashav phalaireva. Uthisi karma bandhana sanyasi yoga yukutatma yamukutu maam paishasi samoham sarvabhutesh namedeshusti na praya evajante tu maam bhakta maitetesh chapriham alpiche sudaracharo bhajite maam ananyabhak sadhari vocha mantaira sanyak vyavarsito hisa kripam bhavati dharmatma shishyanti nagachati kantiya prati janishe name bhakta pranashi mamhi partha vipashiti ye pishu pahapununiya sikhyo vaisha tatha shudra Deviyati paramgatim Kim punar brahmana pahinya Bhakta rajar shayas tatha Anya jamma sakham lokam Imam prapyo bhujasumam Manmana bahumat bhakta Bhajaji imam namaskaru Mami vaishai siyukhtaivam Atmanam matarayana Haryum tatsat Srimadbhagavad Gītā Sopanishastu Brahmajāyām Yogaśāstri Śrīkṣṇadasamvāde Rājividyā Rājgahiyogo nāma Navamohodāyā Hari Om Tat Sat Hari Om Tat Sat Hari Om Tat Sat Om Tat Vishnu Parmam Padam Sadā Paśyanti Sūrya Deva Chakyurātatam Tat Viprāsu Vipanyam Jāgrivāṁsā-samandhya-ke-viṣṇo-ryat-parmāṁ-padam Krishna-krishna-kripa-alostam Agati-nāṁ-gatir-bhava Samsārāt-nāhu-magnāṁ Prasīda-purṣotam